जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् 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 जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं
तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं। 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 तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं।
जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् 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 जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं
तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महत्तुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्